इयं संवार्ता मार्च मास विशिष्टं वार्तापत्रं वृत्तनिवेदिका रेणुका बोकारे। विश्वविद्यालयस्य वारङ्गास्थिते अभिनवभारती अन्ताराष्ट्रिय परिसरे श्रीरामकथा सप्ताहः परमोल्लासेन सम्पन्नः। श्रीरामभक्तैः तथा च सन्त तुलसीदास विरचितस्य श्रीरामचरितमानस महाकाव्यस्य मर्मज्ञैः परिसरसञ्चालकैः प्रोफेसर कृष्णकुमार पाण्डेय महोदयैः सप्ताहात्मकं पीयूषवर्षि प्रवचनं विहितम्। परिसरासन्न भक्तश्रोतृभिः अस्य पारायणस्य लाभान्विताः अभूवन्। प्रथमदिने सुहास्यवदनानां श्रीराम सीता लक्ष्मण हनुमतां मनोहारिण्यः प्रतिमाः मङ्गलशोभायात्रया समानीय सविधिः सम्पूज्य प्रतिष्ठापिताः। सप्ताहं यावत् सन्त तुलसीदासेन वर्णितं रामरसम् अनुभवितुं श्रवणसुखदः उत्सवः समाचरितः। परिसरसञ्चालकानां प्राध्यापक कृष्णकुमार महोदयानाम् इयं सङ्कल्पना श्रीरामकथायाः मुख्यसंयोजिकया डॉक्टर रेणुका करन्दिकर महोदयया स्वगणेन सह महता परिश्रमेण साकारीकृता। सम्पूर्णः परिसरः राममयः सञ्जातः इत्येव सर्वे अनुभवन्। अन्तिमदिने च माननीय कुलगुरूणां डॉक्टर अतुलवैद्य महोदयानां करकमलाभ्यां होमादिकं कर्म सम्पन्नम्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य गरिमामयः 14th दीक्षान्तसमारोहः असद्य एव सम्पन्नः। अस्मिन् महोत्सवे विश्वविद्यालयस्य माननीय कुलगुरुभिः डॉक्टर अतुलवैद्य महोदयैः 24-25 तमे वर्षे उत्तीर्णेभ्यः छात्रेभ्यः प्रमुखातिथीनां प्रोफेसर गणपति यादव महोदयानाम् उपस्थितौ आहत्य 14,564 उपाधिप्रमाणपत्राणि प्रदत्तानि। 35 अधिकविषयेषु 54 सुवर्णपदकानि तथा 13 धनराशिपुरस्काराः अपि प्रदत्ताः। बहुभाषाविदे कवयित्र्यै माननीयायै आशा भालचंद्र पांडे महोदयायै मानद विद्यावाचस्पति उपाधिः माननीय कुलगुरूणां डॉक्टर अतुलवैद्य महोदयानां शुभहस्ताभ्यां प्रदत्तः। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयतः मानद विद्यावाचस्पति उपाधिं प्राप्नुवत्सु सा प्रथमा महिला अस्ति। तस्याः बहुभाषिक उत्कृष्ट साहित्य निर्मितये साहित्यक्षेत्रे असाधारण योगदानाय च अयं महान् गौरवः विश्वविद्यालयेन कृतः। कृत्रिम बुद्धिमत्तायाः युगेऽस्मिन् संस्कृतभाषा नितान्तं प्रासङ्गिकी वर्तते। भगवद्गीता सदृशाः ग्रन्थाः अद्यापि अस्माकं मार्गदर्शकाः सन्ति। अद्यतन जागतिक संघर्षेषु अपि गीता जीवनबलं यच्छति इति मुख्यातिथिभिः प्रोफेसर गणपति यादव महोदयैः प्रतिपादितम्। छात्रान् उद्दिश्य ते अवदन् सततं शिक्षणम् उच्चशिखरम् आरोहता मानवीय संवेदनानां संस्मरणं स्वज्ञानस्य च उपयोगः समाजकल्याणाय एव इति 3 सूत्राणि छात्रैः सर्वदा स्मर्तव्यानि। दीक्षांत समारोहस्य अध्यक्षाः माननीय कुलगुरवः डॉक्टर अतुलवैद्य महोदयाः न्यगदन् उपाधिप्राप्त्या विद्यार्थी सर्वज्ञः न भवति। प्रत्युत अमुष्मात् क्षणात् ज्ञानवर्धनस्य नवः उपक्रमः आरभ्यते। सर्वैः छात्रैः स्वज्ञानस्य उपयोगः समाजस्य राष्ट्रस्य च कल्याणाय कर्तव्यः। कालिदास संस्कृत विश्वविद्यालयः संस्कृतक्षेत्रे भारतीय ज्ञानपरम्परायाः प्रामाणिकं केन्द्रं भवेत्। अस्याः ज्ञानप्रसारयात्रायाः विस्तारः नालन्दातः वारङ्गापर्यन्तं भवेत् इति मे दृढसङ्कल्पः। MA आचार्य संस्कृतमिति विषये सर्वाधिकगुणान् प्राप्य सर्वविद्याशाखासु च प्रथमस्थानं लब्ध्वा धनश्री सुभाष लोणकर नाम्न्यै छात्रायै माननीय कुलपति सुवर्णपदकेन साकं सर्वाधिकानि 11 सुवर्णपदकानि 1 धनपुरस्कारश्च प्रदत्तः। विश्वविद्यालयस्य रामटेक वारंगा रत्नागिरी परिसरेषु सर्वोत्कृष्ट बहुमुखी प्रतिभा प्रदर्शनाय श्री समर्थ सद्गुरु शंकर महाराज रसाळ स्मृति सुवर्णपदकं अनुज रवि मंचावार नाम्ने छात्राय ससम्मानं प्रदत्तम्। एतदतिरिक्तं विविध परीक्षासु प्रथमस्थानं प्राप्तवद्भ्यः छात्रेभ्यः पदकानि पुरस्काराश्च वितरिताः।
वेदविद्या संकायात उन्मेष बोहटे, संस्कृत तथा संस्कृतेतर भाषा संकायात भारत पांडुरंग मिसाळ, भारतीय धर्म तत्वज्ञान तथा संस्कृती संकायात सानिका अवधूत बाम, शिक्षणशास्त्र तथा संकीर्ण विद्या शाखा संकायात अतुल भुजंगराव ठाकरे, प्राचीन भारतीय विज्ञान तथा मानव्यशास्त्र संकायात देउलपल्ली अन्वेषः इत्येतेभ्यः तेषां सर्वोत्कृष्ट शोधप्रबन्धेभ्यः सुवर्णपदकानि प्रदत्तानि। तथा च महाकवि भास्कर भट्ट बोरीकर स्मृति पुरस्कारः, संस्कृत तथा संस्कृतेतर भाषा संकाये महानुभाव साहित्ये उत्कृष्ट संशोधनार्थं भारत पांडुरंग मिसाळ महोदयाय, गोविंद केरबा शिंदे महोदयाय च प्रदत्तः। संस्कृताध्ययने वैज्ञानिक दृष्टिकोणस्य स्वीकारः अत्यावश्यकः। संस्कृतशास्त्रेषु निहितस्य विज्ञानस्य अध्ययनं कृत्वा छात्रेषु वैज्ञानिकदृष्टेः बीजारोपणं कर्तव्यम्। संस्कृतशास्त्राणि विज्ञानञ्च उभयमपि परस्परावलम्बित्वेन गच्छेताम्। एतादृश्याः संशोधकदृष्ट्याः निर्माणमेव अस्माकं परमं कार्यम् इति ज्ञानवर्धकं प्रतिपादनं परमपूज्यैः श्री श्री शंकर भारती महास्वामिभिः पीठाधिपतयः येड्तोरे योगानंदेश्वर सरस्वती मठः कृष्णराजनगरं कर्णाटकं विश्वविद्यालये स्वशुभागमन प्रसंगे कृतम्। आदरणीयानां स्वामिनाम् आशीर्वादैः विश्वविद्यालय परिवारः अनुगृहीतः। माननीय कुलगुरुभिः डॉक्टर अतुल वैद्य महोदयैः विश्वविद्यालयस्य रत्नागिरी उपकेन्द्रस्य सन्दर्शनं कृता। अस्मिन् अवसरे तैः उपस्थितछात्रेभ्यः रत्नागिरीनगरस्य विविधसंस्थानां पदाधिकारिभ्यश्च मार्गदर्शनं कृतम्। भारतीयज्ञानपरम्परा वेदाः उपनिषदः दर्शनशास्त्राणि च सामान्यान् जनान् प्रति सरलतया वैज्ञानिकपद्धत्या च प्रापयितुं नूतनप्रकल्पानाम् आवश्यकता वर्तते इति तैः प्रतिपादितम्। माननीय कुलगुरुभिः उपकेन्द्रस्य विविधप्रकाशनानां प्रकल्पानाञ्च ईक्षणं कृतम्। तैः धर्मशास्त्रे अन्तर्विषयीयं संशोधनम् इति पूर्णताप्राप्तस्य प्रकल्पस्य विशेषतः श्लाघा कृता। रत्नागिरी उपकेन्द्रे नूतनीकृतसभागृहस्य उद्घाटनं माननीय उद्योगमन्त्रिणां श्री उदय सामंत महोदयानां शुभहस्ताभ्यां सम्पन्नम्। रत्नागिरी उपकेन्द्रे विविधमूलभूतसुविधानां निर्माणशृङ्खलायां 30 आसनक्षमतायुक्तस्य अस्य भव्यसभागृहस्य उद्घाटनं जातम्। विश्वविद्यालयस्य माननीय कुलगुरूणां डॉक्टर अतुल वैद्य महोदयानां मार्गदर्शने रत्नागिरी उपकेन्द्रस्य सञ्चालकस्य डॉक्टर दिनकर मराठे महोदयस्य च नेतृत्वे अस्य सभागृहस्य नूतनीकरणं सम्पन्नम्। अस्य कार्यस्य कृते माननीयैः उदय सामंत महोदयैः विशेषनिधिः प्रदत्तः आसीत्। महिला दिनम् उपलक्ष्य विश्वविद्यालयस्य महिलाकक्षः अंतर्गत तक्रार निवारण समिति इत्येतयोः संयुक्त विद्यमाने आरोग्यपरीक्षण शिबिरस्य आयोजनं सद्यः एव जातम्। विश्वविद्यालये कार्यरत सर्वकर्मयोगिनीनां हीमोग्लोबिन्, रक्तचापः, रक्तशर्करा इत्यादीनां परीक्षणं कृतं। तासां स्वास्थ्यार्थं जागरूकता निर्मिता। केन्द्रीय संस्कृत विश्वविद्यालयेन मीडिया फाउंडेशन संस्थया च संयुक्ततया आयोजिते भारतीय युवा संसद इति नागपुरे सम्पन्ने चतुर्दिवसीय कार्यक्रमे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन सहकारी संस्थारूपेण कार्यक्रमस्य व्यवस्थापनार्थं सर्वविधं साहाय्यं प्रदत्तम्। तत्र विश्वविद्यालयस्य 17 छात्रैः सोत्साहं सहभागः स्वीकृतः। माननीय कुलगुरूणां डॉक्टर अतुल वैद्य महोदयानां मार्गदर्शने विश्वविद्यालयेन स्वसहभागः अंकितः। काञ्चीपुरे आयोजितायाम् अखिल भारतीय शास्त्रीय स्पर्धायां विश्वविद्यालयस्य 11 छात्राः विविधासु शास्त्रीय स्पर्धासु भागम् अगृह्णन्। तत्र काव्यशलाका परीक्षायाम् अथर्व भारद्वाजः रजतपदकेन सह द्वितीयं स्थानं प्राप्तवान्। भारतीय विद्वत् परिषदा शरण्या संस्थया च नवदेहली नगरे आयोजितायां भारती नारीसे नारायणी इति राष्ट्रीय संगोष्ठ्यां प्रोफेसर कविता होले महोदयया, डॉक्टर रेणुका बोकारे महोदयया च विश्वविद्यालयस्य प्रतिनिधित्वं कृतम्। अस्यां संगोष्ठ्यां माननीय उच्चशिक्षणमन्त्रिणां श्री धर्मेन्द्र प्रधान महोदयानां करकमलाभ्यां विश्वविद्यालयेन सम्पादितस्य स्वयं सिद्धा इति पुस्तकस्य प्रकाशनं जातम्। इति संवार्ता समाप्ता। शुभदिनम्।